तमहं भजामि सृष्टिस्थितिप्रलयसाधनशक्तिरेका छायेव यस्य भुवनानि विभक्ति दुर्गा इच्छानुरूपमपि यस्य न ज्येष्ठदेशा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा नदीविकारविशेषयोगात् सञ्जायते नैतपृथगस्ति हेतोः यः शम्भुतामपि तथा समुपैदिकार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिने महिरशान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्तादृगेव हितविष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणार्थमजरे भजति स्म योगा निद्रामनञ्च जगदष्टसरोमरूपः आधारशक्तिमवलम्ब्य परां स्वबोधिं गोविन्दमादिपुरुषं तमहं भजामि यस्यैकनिष्वसितकालमथावलम्ब्य जीवन्ति लोमविददाजगदण्डनाथाः विष्णुर्महान् यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वान्यताश्मसकलेषु विदेषु तेजः श्रियं कियत् प्रकटयत्यभितत्त्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधायुम्भा वन्दे प्रणामसमये सगणाधिराजः दिग्नान्दिहन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्ने मही गगनमस्तु मरुद्दिशश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्माद्भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यक्षक्षुरेश सविता सकलग्रहाण राजा समस्तसुरमूर्तिरशेषतेजाः यस्याज्ञया भ्रमति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोदपापनिचयश्रुतयस्तमांसि ब्रह्मादिकीटपदगानधयश्च जीवाः यद्दत्तमात्रविभवः प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्मिन्